नमस्कारः मित्राणि। अद्य वयं यदा तदा इति पदद्वयम् उपयुज्य वाक्यानि रचयामः। यदा वृष्टिः भवति तदा मयूरः आनन्देन नृत्यति। यदा माता आह्वयति तदा पुत्रः आगच्छति। यदा शिक्षकः प्रश्नां पृच्छति तदा छात्रः उत्तरं ददाति। यदा पितामही कथाः श्रावयति तदा वयं कुतूहलेन शृण्मः। यदा ते वस्त्रापणं गतवन्तः तदा तत्र सुन्दराणि वस्त्राणि स्थापितानि आसन्। यदा विद्यालयात् विरामः भवति तदा बालकाः क्रीडन्ति। यदा भवती आगच्छति तदा वयं मन्दिरं गच्छामः। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।